वेलकम टू ईपीजी पाठशाला। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठे व्याकरण विभागे आचार्योऽस्मि। अद्य प्रथमाह्निके त्रयोदशम् आनुषंगिक प्रयोजनं सुदेवो असि इति प्रयोजनस्य विचारः क्रियते। एवं यथा व्याकरणाध्ययनस्य प्रयोजनानि प्रोक्तानि एवं वेदाध्ययनस्य प्रयोजनान्यपि कथनीयानि किल। तेषां कथनाभावे कारणं किम् इत्यंशः विचार्यते। एवं साधुशब्दानाम् असाधुशब्दानां च मध्ये साधुशब्दानामेव उपदेशः ज्यायाम् इति च अंशः निरूप्यते। कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति यदा शङ्का कृता तदानीं द्विविधानि प्रयोजनानि प्रोक्तानि महाभाष्ये भगवता भाष्यकृता। आद्यानि प्रयोजनानि मुख्यप्रयोजनानि इति कथ्यन्ते। यथा रक्षा, ऊहः, आगमः, लाघवम्, असन्देहः इति पञ्चमुख्यप्रयोजनानि। तदनन्तरम् इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि इत्येवं त्रयोदश आनुषंगिक प्रयोजनानि च वर्णितानि भाष्ये। एतावत् पर्यन्तं 12 आनुषंगिक प्रयोजनानि विस्तरेण विचारितानि। सम्प्रति अन्त्यम् अर्थात् त्रयोदशं प्रयोजनं सुदेवो असि वरुण इत्याख्यम् अस्मिन् पाठे विचार्यते। एवं व्याकरणशास्त्रं नाम वेदांगं भवति। नाम वेदस्य अंगभूतमिदं व्याकरणम्। अंगिनः वेदस्य प्रयोजनानि अकथयित्वा कथं वा तदंगभूतस्य व्याकरणाध्ययनस्य प्रयोजनानि एव वर्ण्यन्ते। नाम व्याकरणाध्ययनस्य प्रयोजनानि वर्ण्यन्तां नास्ति शङ्का, किन्तु इदं च वेदांगं भवति। एतद् वेदांगस्य अंगी यः वेदः भवति तदध्ययनस्यापि प्रयोजनानि कथनीयानि, तानि तु न कथितानि इति न्यूनता अत्र प्रतिपादिता। अतः इयं शङ्का यदा अत्र महाभाष्ये कृता तस्याः शङ्कायाः निवारणं विस्तरेण क्रियते। एवं शब्दाः द्विविधाः भवन्ति इति। साधुशब्दाः एवं अपशब्दाश्च इति। एतेषां द्विविधानां शब्दानां नाम साधुशब्दानाम् अपशब्दानां च मध्ये केषाम् उपदेशः कर्तव्यः इति शङ्कायाम् अपशब्दानाम् उपदेशापेक्षया साधुशब्दानाम् उपदेश एव ज्यायान् इत्यंशः यः निरूपितः महाभाष्ये सोऽपि अंशः अत्र प्रस्तूयते। व्याकरणाध्ययनस्य प्रयोजनं त्रयोदशम् इदं भवति। यथा सुदेवो असि वरुण यस्य ते सप्त सिन्धवः अनुक्षरन्ति काकुदं सूर्म्यं सुशिरामिव इति। अयं च ऋग्वेदस्थः मन्त्रः वरुणदेवस्य स्तुतिपरः।
हे वरुण त्वं यस्य इत्युक्ते यतः इत्यर्थः। नाम यद्यपि अत्र यस्य इति षष्ठी विभक्त्यन्तं पदं, किन्तु पञ्चम्यर्थः अत्र वक्तव्यः, नाम व्यत्ययः इत्युच्यते। सुदेवः सत्यदेवः, नाम यस्मात् कारणात्, यस्य इत्युक्ते यस्मात् व्याकरणज्ञानरूपात् कारणात् त्वं सत्यदेवः अतः एव इत्युक्ते तस्मात् व्याकरणज्ञानादेव अन्येऽपि सत्यदेवाः भवन्ति। ते नाम तव सप्तसिन्धवः इत्युक्ते सप्तसागराः इव सप्तविभक्तयः सन्ति। अत्र अस्माभिः इदं ज्ञायते, प्रथमादयः सप्तम्यन्ताः विभक्तिसंज्ञाः प्राचां व्यवहारः तथा अस्ति, स एव व्यवहारः अत्रापि स्वीक्रियते। अतः हे वरुण ते नाम तव सप्तसिन्धवः सप्तसागराः यथा तद्वत् सप्तविभक्तयः, अत्र सप्तविभक्तयः इत्युक्ते सप्तविभक्त्यन्ताः शब्दाः इत्यर्थः। अत्र सिन्धवः इति शब्दः प्रयुक्तः भाष्ये। सिन्धु शब्दः प्रकृते समुद्रवाचकः, यथा उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्णवः इत्यमरकोशः। एवम् अत्र मन्त्रे काकुदम् इति पदं वर्तते। काकुदं नाम तालु इत्यर्थः। यथा इचु यशानां तालु इत्युच्यते, तस्य तालु इति स्थानस्यैव पर्यायः भवति काकुदम् इति। तत् प्राप्य अर्थात् काकुदं नाम तालु प्राप्य अनुक्षरन्ति प्रकाशन्ते। के प्रकाशन्ते? सप्तविभक्तयः। अत्र विभक्तिशब्देन कः अर्थः स्वीकर्तव्यः इत्युक्ते विभक्त्यन्ताः शब्दाः। कुतः इत्युक्ते केवलानां विभक्तीनां कुत्रापि प्रयोगः न भवति। कुतः? न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः इति निषेधात्। अतः तत्प्राप्य इत्युक्ते तालुस्थानं प्राप्य अनुक्षरन्ति इत्युक्ते सर्वविभक्त्यन्ताः शब्दाः प्रकाशन्ते। अत्र काकुदं नाम तालु इत्युक्तम्। अत्र अमरकोशः प्रमाणम्। रदनादशनादन्तारदास्तालु तु काकुदम् इति। अत्र मन्त्रे दृष्टान्तः उक्तः सूर्म्यं सुशिरामिव इति। सूर्म्यम् इत्युक्ते सूर्मिम् इत्यर्थः। अत्र ईकारान्तः स्त्रीलिङ्गः सूर्मी इति शब्दः गौरी शब्दवत्। ततः द्वितीया विभक्ति एकवचने सोजसमोट् इत्यादिना सूत्रेण अम् प्रत्यये कृते सति सूर्मी अम् इति स्थिते अत्र वस्तुतः अमिपूर्वः इति सूत्रेण पूर्वरूपं कर्तव्यं। यथा गौरी अम् इति स्थिते पूर्वरूपे कृते गौरीम् इति भवति, तद्वत् प्रकृतेऽपि पूर्वरूपं कर्तव्यं। किन्तु वा छन्दसि इति सूत्रेण इदं पूर्वरूपं वैकल्पिकम्। अतः अत्र पूर्वरूपं न प्रवर्तते,
अस्य पूर्वरूपस्य अभावे इको यणचि इति सूत्रेण ईकारस्य स्थाने यणादेशे यकारे सूर्म्यु अम् सूर्म्यम् इत्यर्थः। अत्र सूर्मि इति शब्दस्य कः अर्थः इत्युक्ते शोभना प्रतिमा इत्यर्थः। अस्मिन् अर्थे प्रमाणं भवति अमरकोशकारस्य वचनं, यथा सूर्मी स्थूणायः प्रतिमा इति। नाम सूर्मी स्थूणा अयः प्रतिमा इति। एते त्रयः शब्दाः पर्यायः, नाम अयः प्रतिमा इत्यर्थः सूर्मी इति शब्दस्य। सुशिराम् इत्युक्ते सच्छिद्रां सूर्म्यं प्रविश्य अग्निः यथा तत्रत्यं मालिन्यं भस्मीकृत्य प्रतिमां शुद्धां करोति। नाम प्रतिमा, अयः प्रतिमा यदा निर्मिता भवति तस्यां प्रतिमायां निर्माणात् परं किञ्चित् मालिन्यं दृश्यते। इदं मालिन्यं कथं दूरीभवति इत्युक्ते अग्नौ स्थापनेन प्रतिमायाः मालिन्यं दूरीभवति। तदानीं मालिन्यस्य दूरीभवने प्रतिमा शुद्धा भवति। अतः अग्निः यथा प्रतिमायां विद्यमानं मालिन्यं दूरीकृत्य तां प्रतिमां शुद्धां करोति, तद्वत् सप्तविभक्तयः पूर्वमुक्तम् इत्युक्ते विभक्त्यन्ताः शब्दाः तालुदेशे प्रकाशं प्राप्य किं कुर्वन्ति इत्युक्ते वाचि भवं मालिन्यं दूरीकुर्वन्ति। नाम कदा शब्दः शुद्धः भवति इत्युक्ते विभक्त्यन्तत्वेन प्रयुज्यते चेत् तादृश विभक्त्यन्तप्रयोगेण वाचि यन्मालिन्यं भवति तत् दूरीभवति। अत एव कारणेन हे वरुण त्वं सत्यदेवः इति व्यवह्रियसे लोके। अतः वयमपि सत्यदेवाः भवेम इति ये चिन्तयन्ति तैः सर्वैरपि अवश्यं व्याकरणमध्येयमेव इति अस्य वेदमन्त्रस्य अर्थः। अत्र किञ्चित् प्रसङ्गात् उच्यते। अनृतं द्विविधं भवति, अर्थानृतं शब्दानृतम् इति भेदात्। किमिदम् अर्थानृतं नाम इति आदौ विज्ञाय अनन्तरं प्रकृते शब्दानृते प्रविशामः। कश्चन पुरुषः चिन्तयन्ति कस्मैचित् ब्राह्मणाय रजतं देयम् इति, किन्तु कदाचित् भ्रान्त्या रजतस्य स्थाने रङ्गं यदि ददाति, नाम तदपि रङ्गोऽपि रजतवदेव भवति, अत एव भ्रान्तिः। तद्रीत्या सः रजतस्य स्थाने रङ्गं ददाति चेत् तद् भवति अर्थानृतम् इति। एवम् अर्थानृतं भवति चेत् अनर्थस्य हेतुः भवति। अनैव रीत्या साधुशब्दे प्रयोक्तव्ये सति यः असाधुं शब्दं प्रयुङ्क्ते तद्भवति शब्दानृतम् इति। तादृशस्य शब्दानृतस्य अभावादेव वरुणः सत्यदेवः सम्पन्नः। सत्यदेवः इत्यत्र अंशद्वयमस्ति। सत्य इत्येकः अंशः, देवः इत्यपरः अंशः। सत्येन दीव्यति इति सत्यदेवः। सः सत्यदेवः
यथा स्वर्गवासी भवति तद्वत् विदितव्याकरणाः इत्युक्ते वैयाकरणाः अपि सत्यदेवाः इत्युक्ते स्वर्गवासिनः भवन्ति इत्यर्थः। अनया रीत्या शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु अन्त्यं नाम त्रयोदशं सुदेवो असि वरुण इत्याख्यं प्रयोजनं व्याख्यातम्। एतावता त्रयोदश आनुषङ्गिकप्रयोजनानि अर्थात् गौणप्रयोजनानि विचारितानि इति आनुषङ्गिकप्रयोजनानां विचारः सम्पन्नः। पुनरपि एकवारं वयं चिन्तयामश्चेत् कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति शङ्कायाः समाधानत्वेन रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति पञ्चमुख्यप्रयोजनानि प्रोक्तानि। तदनन्तरम् इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि इत्येवं तेसुराः इत्यारभ्य सुदेवो असि वरुण इति यावत् त्रयोदश गौणप्रयोजनानि वर्णितानि। सम्प्रति अन्यः विचारः प्रस्तूयते। नाम वेदाध्ययनप्रयोजनविषयिणी काचन शङ्का कृता भाष्ये। कथं शङ्का कृता इति चेत् किं पुनरिदं व्याकरणमेव अधिजिगांसमानेभ्यः प्रयोजनम् अन्वाख्यायते न पुनः अन्यदपि किञ्चित् ओम् इत्युक्त्वा वृत्तान्तशः शम् इत्येवमादीन् शब्दान् पठन्ति इति भाष्ये शङ्का कृता। अत्र भाष्ये अधिजिगांसमानेभ्यः इति पदं प्रयुक्तम्। नाम अध्येतुम् इच्छद्भ्यः इत्यर्थः। अधि इत्युपसर्गपूर्वकात् इङ् अध्ययने इत्यस्मात् धातोः कर्मणः समानुकर्तृकादिच्छायां वा इति सूत्रेण इच्छायाम् अर्थे सन् प्रत्यये इङश्च इति सूत्रेण इङ् इति धातोः स्थाने गम् आदेशे सन्नन्तप्रक्रियायाञ्च अधिजिगांसमानाः इति रूपं सिद्ध्यति। तस्य शब्दस्य चतुर्थी विभक्ति बहुवचनान्तं पदमिदम् अधिजिगांसमानेभ्यः इति। अन्वाख्यायते इति पदं श्रूयते। नाम उच्यते इत्यर्थः। अत्र नाम अन्वाख्यायते इत्यत्र अनु आम् इत्युपसर्गद्वयपूर्वकात् ख्या प्रकथने इत्यस्मात् धातोः कर्मणि लटि अन्वाख्यायते इति शब्दः निष्पन्नः उच्यते इत्यर्थः। अनन्तरं भाष्ये वृत्तान्तशः इत्युक्तम्। वृत्तान्तः नाम प्रपाठकः इत्यर्थः। तस्माद् वृत्तान्तशब्दात् संख्यैकवचनाच्च वीप्सायाम् इति सूत्रेण शस् प्रत्यये कृते वृत्तान्तशः इति भवति। अयञ्च शस् प्रत्ययः स्वादिषु द्वितीया बहुवचनान्तः यः सः न, किन्तु तद्धितप्रकरणे पठितः अयं शस् प्रत्ययः अन्यः। अनन्तरम् इत्येवमादीन् इत्युक्ते शम् इत्येवमादीन् शब्दान् पठन्ति इत्युक्तम्। अत्र आदिशब्देन स्वस्ति इति शब्दस्य ग्रहणम्। अत्र अनया रीत्या यदा शङ्का कृता पुनरपिच्यते शङ्कायाः सारः कः इत्युक्ते व्याकरणं हि वेदाङ्गं भवति। वेदस्येदमङ्गं
अतः अंगीभूतस्य वेदस्य अध्ययने प्रयोजनानि न कथितानि अंगस्य व्याकरणाध्ययनस्य प्रयोजनानां कथनं कथं युज्यते इति या शंका पूर्वं विहिता तत्र एवं समाधानमुक्तं भगवता भाष्यकृता पतञ्जलिना। कथम् इत्युक्ते पुराकल्पे एतदासीत् संस्कारोत्तरकालं ब्राह्मणाः व्याकरणं स्म अधीयते तेभ्यः तत्तत् स्थानकरणनादानुप्रदानज्ञेभ्यः वैदिकाः शब्दाः उपदिश्यन्ते। अद्यत्वे न तथा वेदमधीत्य त्वरिताः वक्तारो भवन्ति। वेदान्नो वैदिकाः शब्दाः सिद्धाः लोकाच्च लौकिकाः अनर्थकं व्याकरणम् इति। तेभ्यः एवं विप्रतिपन्न बुद्धिभ्यः अध्येतृभ्यः आचार्यः इदं शास्त्रम् अन्वाचष्टे इमानि प्रयोजनानि अध्येयं व्याकरणम् इति। अत्र भाष्यकाराणाम् अयमाशयः। पुराकल्पे इत्युक्ते युगान्तरे इत्युक्ते प्राचीने युगे इत्यर्थः। संस्कारोत्तरकालम् इति पदं प्रयुक्तम्। संस्कारोत्तरम् इत्यत्र संस्कारात् उत्तरम् इत्येवं पंचमी तत्पुरुष समासः। अनन्तरं संस्कारः इति शब्दः प्रयुक्तः। प्रकृते संस्कारः नाम उपनयनाख्यः संस्कारः। व्याकरणं स्म अधीयते इत्युक्ते व्याकरणशास्त्राध्ययनं चक्रुः। अत्र अधीयते इति लट् श्रूयते, किन्तु अयं लट् प्रयोगः परोक्षे भूते प्रयुक्तः। कथं लट्स्मे इति सूत्रेण, नाम परोक्षे लिट् इति सूत्रेण परोक्षे भूते यः लिट् प्राप्तः तदपवादतया अयं लड् विहितः। अनन्तरं भाष्ये तेभ्यः इति वर्तते, नाम अधीतव्याकरणेभ्यः इति। स्थानं नाम कण्ठताल्वादि स्थानं, नाम अकुह विसर्जनीयानां कण्ठः इजेशानां तारुर्ड्रशाणां मूर्ध लुतलसानां दन्तः इत्येवमादिकम्। करणं नाम स्पृष्टः ईशस्पृष्टः इत्यादि आभ्यन्तरप्रयत्नः यः वर्तते तत् अत्र करणशब्देन गृह्यते। अनन्तरं नादानुप्रदानः इति वर्तते। अत्र नादः इति शब्दस्य बाह्यप्रयत्नेषु अन्यतमः इत्यर्थः। अनुप्रदानः नाम बाह्यप्रयत्नः, नाम एकादशविधः बाह्यप्रयत्नः यः उक्तः सः अत्र स्वीकरणीयः। अनन्तरम् अत्र भाष्ये स्थानकरणनादानुप्रदानज्ञेभ्यः इति वर्तते। स्थानञ्च करणञ्च नादानुप्रदानश्च स्थानकरणनादानुप्रदानानि तानि जानाति इत्यर्थे स्थानकरणनादानुप्रदान इत्याख्य कर्मोपपदात् ज्ञाधातोः आतो अनुपसर्गेकः इति सूत्रेण क इति प्रत्यये, नाम ज्ञाधातोः क प्रत्यये आतो लोप इति च इति सूत्रेण आकारस्य लोपे स्थानकरणनादानुप्रदानज्ञाः इति भवति तेभ्यः इत्यर्थः।
अद्यत्वे इति भाष्ये वर्तते। अद्यत्वे नाम अस्मिन् काले इत्यर्थः। न तथा नाम युगान्तरे यथा आसीत् तद्वत् इदानीं नास्ति। अद्यत्वे नाम इदानीम् इत्युक्ते सम्प्रतीतनार्थः महाभाष्यकाराणां काले इत्यर्थः। वेदमधीत्य इत्युक्ते वेदाध्ययनं कृत्वा त्वरिताः नाम विवाहादौ त्वरमाणाः। अत्र त्वरिताः इत्यत्र त्वरा येषां सञ्जाता इत्यस्मिन् अर्थे तदस्य सञ्जातमिति तारकादिभ्य इतच् इति सूत्रेण इतच् प्रत्यये कृते त्वरा इत्यस्मात् इतच् प्रत्यये कृते चकारस्य अनुबन्धलोपे यस्येति सूत्रेण त्वरा शब्दे आकारस्य लोपे च त्वरिताः इति। त्वरिताः नाम त्वरमाणाः वक्तारः भवन्ति इत्युक्ते वेदाध्यापकाः भवन्ति। ते एवं चिन्तयन्ति वेदात् इत्युक्ते वेदाध्ययनात् वैदिकाः इत्युक्ते वेदे प्रयुक्ताः ये शब्दाः ते ज्ञाताः। एवं लोकात् इत्युक्ते लोके वयं तिष्ठामः इति हेतोः लौकिकाः इत्युक्ते लोके प्रयुज्यमानाः शब्दाः ज्ञाताः। अतः किमर्थं व्याकरणमध्येयं? किं वेदशब्दानां ज्ञानार्थं वा नो चेत् लौकिकानां शब्दानां ज्ञानार्थं वा? उभयमपि नास्त्यत्र प्रयोजनं। कुतः इत्युक्ते वैदिकानां शब्दानां ज्ञानं भवति वेदाध्ययनादेव। एवं लोके तिष्ठामः इति हेतोः लौकिकाश्च शब्दाः अस्माभिः ज्ञायन्ते। अतः अनर्थकम् इत्युक्ते न विद्यते अर्थः यस्य तद् अनर्थकम् निष्प्रयोजनं व्याकरणाध्ययनम् इति ये मन्यन्ते तादृशेभ्यः विप्रतिपन्नेभ्यः इत्युक्ते विरुद्धमतिभ्यः अध्येतृभ्यः नाम निष्प्रयोजनं व्याकरणाध्ययनम् इति पदभ्यः वेदविद्भ्यः आचार्यः इत्युक्ते भगवान् भाष्यकारः इदं शास्त्रम् अन्वाचष्टे मुख्य प्रयोजनानि गौण प्रयोजनानि च वर्णयति इत्यर्थः। इमानि इत्युक्ते प्रागुक्तानि प्रयोजनानि सन्ति इति हेतोः सप्रयोजनत्वात् व्याकरणमध्येयम् इति भाष्यकाराणाम् आशयः। अत्र लौकिक वैदिक भेदेन शब्दस्य द्वैविध्यं पूर्वं प्रोक्तम्। लौकिकाः वैदिकाश्चेति इति। तत्र शब्दस्य लक्षणं प्रोक्तं। यथा अथ गौरित्यत्र कः शब्दः इति प्रश्ने सति पूर्वपक्षित्वेन बहु उक्त्वा अन्ते शब्दलक्षणं प्रोक्तं। यथा येनोच्चारितेन सास्ना लाङ्गूल ककुद खुर विषाणिनां सम्प्रत्ययो भवति सः शब्दः इति शब्दस्य इदमेकं लक्षणम्। द्वितीयोऽपि लक्षणं प्रोक्तं प्रतीतपदार्थकः ध्वनिः शब्द इत्युच्यते इत्येवं शब्दस्य द्विविधं लक्षणम् उक्तम्। मुख्यगौणप्रयोजनानि च वर्णितानि। तदनन्तरं प्रश्नः विहितः शब्दानुशासनम् इदानीं कर्तव्यं। किं शब्दोपदेशः कर्तव्यः आहो स्वित् अपशब्दोपदेशः कर्तव्यः आहो स्वित् उभयोपदेशः इति। इदानीम् इत्युक्ते सम्प्रति इत्यर्थः। अत्र इदानीम् इति शब्दे इदं शब्दात् दानीं च इति सूत्रेण तद्धितः दानीं प्रत्ययः क्रियते। एवं इदं शब्दस्य स्थाने इदम् इष् इति सूत्रेण इष् आदेशे च इदानीम् इति। एतर्हि सम्प्रति इदानीम् अधुना साम्प्रतं तथा इति। एतावता शङ्कायाः आशयः कः इत्युक्ते शब्दानुशासनं कर्तव्यं। साधुशब्दानाम् उपदेशः अत्र कर्तव्यो वा नो चेत् अपशब्दानाम् उपदेशः कर्तव्यः अथवा
उभयेषाम् उपदेशः कर्तव्यो वा इति शङ्कायाः आशयः। अत्र पूर्वमे उक्तं शब्दानुशासनं शब्दानाम् अनुशासनं कर्तव्यं कथं कर्तव्यं नाम कथं निरूपणीयम् इति। शब्दोपदेशः इत्युक्ते साधु शब्दानाम् उपदेशः पाठः इत्यर्थः। आहोस्वित् नाम अथवा इत्यर्थः। अत्र आहोस्वित् इति शब्दे आहो तथा स्वित् इति निपातद्वयसमुदायः वर्तते। आहोस्वित् इत्यत्र निपातद्वयसमुदायः। आहो उताहो किमुत विकल्पे किमुत च इति अमरकोशः। एवं स्वित् प्रश्ने च वितर्के च इति। अतः स्वित् इति निपातः प्रश्ने अर्थे प्रयुज्यते। इदानीम् अनयोर्द्वयोः आहो तथा स्वित् इत्यनयोर्द्वयोः निपातयोः योजने आहो स्वित् इति शब्दः अथवा इत्यर्थः। अपशब्दोपदेश इत्युक्ते असाधुशब्दानाम् उपदेशः पाठः। आहोस्वित् अथवा उभयोपदेशः इत्युक्ते साधुशब्दानाम् असाधुशब्दानां च पाठः कर्तव्यः इत्युक्ते विधातव्यः। इत्येवं त्रिविधस्य पाठस्य सम्भवात् कः प्रकारः अत्र आश्रयणीयः इति संशयः। शङ्कायाः उत्तरमुक्तं भोः अन्यतरोपदेशेन कृतं स्यात् तद्यथा भक्ष्यनियमेन अभक्ष्यप्रतिषेधो गम्यते। अत्र दृष्टान्तः पञ्चनखा भक्ष्याः इत्युक्ते गम्यते एतत् अतोऽन्ये अभक्ष्याः इति। अभक्ष्यप्रतिषेधेन च भक्षनियमः तद्यथा अभक्ष्यो ग्राम्यकुक्कुटः अभक्ष्यो ग्राम्यसूकरः इत्युक्ते गम्यते एतत् आरण्यः भक्ष्यः इति। एवं यः अपि यदि तावत् शब्दोपदेशः क्रियते गौः इत्येतस्मिन् उपदिष्टे गम्यते एतत् गाव्यादयः अपशब्दाः इति। अथाप्यपशब्दोपदेशः क्रियेत गाव्यादिषु उपदिष्टेषु गम्यते एतत् गौः इत्येषः शब्दः इति। अन्यतरोपदेशेन इत्युक्ते एकस्य उपदेशेन इत्यर्थः। कृतं स्यात् इत्युक्ते अभीष्टं सिद्धं स्यात् इत्यर्थः। कृतशब्दः अर्थद्वये वर्तते। तदुक्तम् अमरकोशे यथा युगपर्याप्तयोः कृतं। कृतशब्दः युगवाचकत्वेन एवं पर्याप्तता इत्यर्थकत्वेन च प्रसिद्धः वर्तते इति अमरकारस्य आशयः। अयमर्थः साधुशब्दानाम् उपदेशः प्रयोगविध्यर्थः। अवशब्दानाम् उपदेशस्तु प्रयोगनिषेधार्थः। अतः यस्य कस्यापि पक्षस्य आश्रयणे फलं समानमेव। यथा अयमेव पदार्थः भक्षणीयः इत्युक्ते तद्वारा अभक्षणीयस्य पदार्थस्य निषेधः गम्यते। तद्वत् अत्रापि साधुशब्दः प्रयोक्तव्यः इत्युक्ते असाधुशब्दः न प्रयोक्तव्यः इत्येव अर्थः। अत्र भगवता भाष्यकारेण दृष्टान्तः प्रदर्शितः पञ्चनखा भक्ष्याः इति। नाम पञ्चनखा भक्ष्याः इत्युक्ते इदं भक्षणम् अन्येभ्यः भक्षणेभ्यः निवर्तयति। पञ्चनखा इत्यत्र पञ्च नखाः येषां ते पञ्चनखाः इति। अत्र मतभेदेन हस्ति कूर्म व्याघ्रादिवाचकः भवति पञ्चनख शब्दः। स्मृतिवाक्यमेकमत्र वर्तते शशकश्चल्लकी गोधा खड्गी कूर्मश्च पञ्चमः इति। एवमेव अभक्ष्यप्रतिषेधेन च भक्षनियमः क्रियते। अत्रापि पूर्वदेव
अयं पदार्थः न भक्षणीयः इत्युक्ते तद्भिन्नः भक्षणयोग्यः इति गम्यते। अत्र भगवता दृष्टान्तः प्रदर्शितः अभक्ष्यो ग्राम्य कुक्कुटः अभक्ष्यो ग्राम्य सूकरः इत्युक्ते आरण्यः भक्ष्यः नाम आरण्यः कुक्कुटः भक्षणयोग्यः एवं आरण्यः सूकरः भक्षणयोग्यः इति गम्यते इति। अत्र ग्राम्यः इत्युक्ते ग्रामे भवः इत्यस्मिन्नर्थे ग्रामशब्दात् यत् प्रत्ययः क्रियते। कुर्कवाकुस्ताम्रचूडः कुक्कुटश्चरणायुधः इति अमरकोशः कुक्कुट शब्दायस्य पर्यायत्वेन कुर्कवाकुः ताम्रचूडः चरणायुधः इत्यादीन् शब्दान् दर्शयति। एवम् अभक्षो ग्राम्य सूकरः वराहः सूकरो घृष्टिः कोलः पौत्री किरिः किटिः इति कोशः। वराहः इत्यर्थः नाम अभक्षो ग्राम्य सूकरः इत्युक्ते ग्राम्ये यो वराहः भवति सः न भक्षणीयः अरण्ये यः सः भक्षयितुं योग्यः। एवम् अभक्षो ग्राम्य कुक्कुटः इत्युक्तेपि अयमेव अर्थः एतादृशेव अर्थः। ग्रामे यः कुक्कुटः भवति स न भक्षणीयः इत्युक्ते अरण्ये भवः कुक्कुटः भक्षणयोग्यः इति यथा तद्वत् इह व्याकरणशास्त्रेपि एवं लोके इव व्यवहारः इत्यर्थः। पक्षद्वयस्य कः सारः इत्युक्ते गौः इति साधुशब्दस्य उपदेशः क्रियते चेत् गावी गोणी गोता गोपोतलिका इत्येवमादयः असाधुशब्दाः इति सिद्ध्यति। प्रकारान्तरेण गावी इत्यादीनाम् उपदेशः नाम गावी गोणी गोता गोपोतलिका इत्येवमाद्याः शब्दाः एव यदि उपदिश्यन्ते तदानीम् एते अपशब्दाः गौः इत्येव साधुशब्दः इति ज्ञातुं शक्यते इति गम्यते नाम बोध्यते इत्यर्थः। गत्यर्थकानां सर्वेषां धातूनां ज्ञानार्थकत्वं सर्वेषु शास्त्रेषु प्रसिद्धं तद्वदत्रापि गम्यते नाम बोध्यते इत्यर्थः। अनया रीत्या यस्य कस्यापि उपदेशे नाम साधुशब्दानाम् उपदेशे वा असाधुशब्दानुपदेशे वा फलं समानम् इति सूचितम्। तदुपरि जिज्ञासा कृता सत्यं भोः नाम साधुशब्दानाम् उपदेशे वा असाधूनां शब्दानुपदेशे वा फलं समानम् इति भवता कथितम् अस्माभिः सुविदितं च। किन्तु अनयोर्द्वयोः पक्षयोर्मध्ये कः पक्षः ज्यायान् भवति इति। अत्र ज्यायः किं पुनरत्र ज्यायः किं मतम् अत्र ज्यायः इति। ज्यायान् ज्यायांसौ ज्यायांसः सकारान्त नपुंसकलिङ्गः। ज्यायसि ज्यायस्यौ ज्यायस्यः ईकारान्त स्त्रीलिङ्गः। ज्यायः ज्यायसि ज्यायांसि सकारात् नपुंसकलिङ्गः नाम प्रशस्यः इत्यर्थः। अत्र ज्याय शब्दस्य प्रक्रिया वस्तुतः प्रशस्य इति शब्दात् द्विवचन विभज्योपदे तरवीयसुनु इति सूत्रेण ईयसुन् प्रत्यये प्रशस्य ईयसुन् इति स्थिते नाम उकारणकरणमन्धलोपे प्रशस्य ईयस् ज्यच इति सूत्रेण प्रशस्य इति शब्दस्य स्थाने ज्य आदेशे ज्य ईयस् ज्यादादीयसः इति सूत्रेण ईयसः ईकारस्य स्थाने आकारादेशे सवर्णदीर्घे च जायस् इति शब्दः नाम प्रशस्तम्। किं पुनरत्र ज्यायः इत्युक्ते किं मतम् अत्र प्रशस्तम् इत्यर्थः। तदानीं समाधानमुक्तं लघुत्वान् शब्दोपदेशः लघीयान् शब्दोपदेशः गरीयान् अपशब्दोपदेशः। कुतः एकैकस्य शब्दस्य बहवोपभ्रंशाः तद्यथा गौरित्यस्य शब्दस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः अपभ्रंशाः इष्टान्वाख्यानोऽपि भवति इति साधुशब्दानुपदेशे एव
उत्तमः इत्युक्तम्। अयमाशयः साध्वसाधशब्दयोः मध्ये लघुत्वात् लघूपायत्वात् शब्दोपदेशः इत्युक्ते साधुशब्दोपदेशेव लघीयान् अतिशयेन लघुः इत्यर्थः। एवम् अपशब्दोपदेशः इत्युक्ते असाधुशब्दोपदेशः गरीयान् अतिशयेन गुरुः इत्यर्थः। एकैकस्य शब्दस्य इत्युक्ते एकैकस्यापि साधुशब्दस्य बहवः इत्युक्ते बहुसङ्ख्याकाः अपभ्रंशाः असाधुशब्दाः भवन्ति। अत्र दृष्टान्तः पूर्वमुक्त एव। गौः इत्यस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः अपभ्रंशाः इति। अपभ्रंशः इत्युक्ते अपशब्दः, अपभ्रंशोपशब्दः स्यात् इत्यमरः। तथा च असाधुशब्दानां पाठापेक्षया साधुशब्दानां पाठे प्रशस्यः इत्यर्थः सिद्ध्यति। अनया रीत्या अस्मिन् पाठे सुदेवो असि इत्याख्यं त्रयोदशम् आनुषङ्गिकप्रयोजनं विस्तरेण विचारितं। तदनन्तरं वेदाङ्गस्य व्याकरणस्य प्रयोजनानि यथा निरूपितानि, नाम अध्ययनप्रयोजनानि यथा निरूपितानि, एवं वेदाध्ययनप्रयोजनानि कुतो नोक्तानि इति शङ्का, तस्याः शङ्कायाः परिहारः। अन्ते साधुशब्दानाम् असाधुशब्दानां च उपदेशे कः पाठः श्रेयान् भवति इत्युक्ते साधुशब्दोपदेश एव ज्यायान् भवति इत्येते अंशाः अत्र विस्तरेण विचारिताः इति शम्।